जैन जी सभायाम् उपस्थिताः सर्वे संस्कृत प्राध्यापकाः संस्कृत छात्राः युवानश्च। अगस्ट मासः अत्यंत महत्वपूर्ण मासः। तस्मिन् अगस्ट मासे देशे बहु देशस्य स्वातन्त्र्यम् अभवत्, राजकीय स्वातन्त्र्यम्। इदं सांस्कृतिक स्वातन्त्र्यार्थं युद्धस्य प्रारम्भः, समरस्य प्रारम्भः एतस्य पुस्तकस्य लोकार्पणद्वारा। राजीव मल्होत्रा महोदयः स्वयं योद्धा अस्ति, अतः 30 वर्षेभ्यः युद्धम् एतत् समग्र विश्वे कुर्वन् अस्ति। वस्तुतः अस्माभिः संस्कृतज्ञैः करणीयं युद्धं वयं न कृतवन्तः। महोदयः राजीव मल्होत्रा महोदयः कृतवन्तः। संस्कृत जगत् राजीव मल्होत्रा महोदयाय ऋणी तिष्ठति। केवलम् एकस्य पुस्तकस्य बैटल फॉर संस्कृति एकस्य पुस्तकस्य संस्कृत अनुवादः न, राजीव मल्होत्रा महोदयस्य सर्वेषां पुस्तकानां संस्कृत अनुवादस्य आवश्यकता अस्ति। संस्कृत विश्वविद्यालयाः, संस्कृत अनुरागी संस्थाः, संस्कृत प्राध्यापकाः सर्वे मिलित्वा एतत् कार्यं कुर्याम इति मम निवेदनम्। किञ्च एतत् यत् पुस्तकमस्ति, पुस्तक लोकार्पणं, पुस्तक प्रकाशनं न पर्याप्तम्। देशे सर्वत्र प्रत्येकं संस्कृत विश्वविद्यालये, प्रत्येकं संस्कृत महाविद्यालये एतद् विषये पुस्तकस्य आधारेण पुस्तक विषयं स्वीकृत्य एकदिन संगोष्ठी भवेत्, व्याख्यानानि भवेयुः। देशे सर्वत्र प्रत्येकं संस्कृत शिक्षकः, प्रत्येकं संस्कृत प्राध्यापकः, प्रत्येकं संस्कृत छात्रः एतत् पुस्तकं पठेत्। मम निवेदनमस्ति, भारतीय भाषा समितेः सदस्य सचिवः श्रीमान् मुरली मनोहर पाठक महोदयः लाल बहादुर शास्त्री विश्वविद्यालयस्य कुलपतिः अस्ति, सः अनन्तरं श्रीमान् श्रीनिवास वर्केडी महोदयः द्वौ मिलित्वा एतत् युद्धं, बौद्धिक युद्धं, बौद्धिक समरः, संस्कृत समरः नाम भारतस्य आत्मनः जागरणाय, सांस्कृतिक पुनरुत्थानाय, भारतीय ज्ञान परंपरायाः पुनर्जागरणाय एतत् युद्धम् अस्ति। एतत् युद्धम् इदानीं संस्कृतज्ञाः इतः परं कुर्युः, देशे सर्वत्र आरम्भं कुर्युः इति मम प्रार्थना। पुस्तक लेखन समये राजीव मल्होत्रा महोदयेन सह संस्कृत संवर्धन प्रतिष्ठान कार्यालये सुदीर्घ चर्चा आसीत्। तदा यद्यपि तस्य विषये अहं जानामि स्म, तथापि तत्र चर्चा समये ज्ञातवान् एतस्य अध्ययनस्य गभीरता, विशालता च कीदृशी महती अस्ति इति। यतः विश्वे सर्वदेशेषु गत्वा 250 यूनिवर्सिटीज, इंडोलॉजी डिपार्टमेंट, संस्कृत डिपार्टमेंट, साउथ एशियन स्टडीज डिपार्टमेंट सर्वत्र गतवान्, 60 अधिक देशेषु गतवान्। गत्वा अध्ययनं कृत्वा इंडोलॉजिस्ट नामकाः किं किं कुर्वन्ति इति सर्वं ज्ञात्वा विषय संग्रहं कृत्वा एतद् पुस्तकं लिखितवान् अस्ति। यथा शास्त्र परंपरायां नव्य न्यायस्य आगमनानन्तरं शास्त्र चर्चायाः काचित् नूतन परंपरा आरब्धा, शास्त्र ग्रंथानां व्याख्यानस्य नूतन शैली आरब्धा, तद्वत् संस्कृत क्षेत्रे बौद्धिक विमर्शे एतत् पुस्तकं, राजीव मल्होत्रा महोदयस्य एतत् पुस्तकं नव परंपरायाः आरम्भं करिष्यति। मम निवेदनमस्ति, संस्कृतज्ञाः, संस्कृत विश्वविद्यालयाः, संस्कृत प्राध्यापकाः वयम् अस्मिन् समये विकसित भारत 2047 संदर्भे अस्माकं पात्रं किम्,
देशे वर्षद्वयतः सनातन धर्म विषये विमर्शः प्रचलति। संस्कृत ज्ञानम अस्माकं योगदानं किं तत्र सहभागिता का? देशे ये एतादृशाः धर्म संबद्धाः संस्कृति संबद्धाः सभ्यता संबद्धाः विमर्शाः समये समये उत्पद्यन्ते, तेषां सर्वेषां विषये ये विमर्शाः भवन्ति तेषु संस्कृतज्ञाः पूर्णतया रणरंगे प्रविश्य बौद्धिक युद्धं कुर्युः। तर्हि एव संस्कृतज्ञानाम् अस्माकं प्रासंगिकता, यतः इदानीं सभ्यतायाः संघर्षः प्रचलति देशे, तस्मिन् संस्कृत प्राध्यापकानां संस्कृत विश्वविद्यालयानां प्रासंगिकता यदि स्यात्, सा प्रासंगिकता एषा एव। तस्मिन् समरे वयम् अग्रे धैर्येण अग्रे गच्छेम। शैत्यं परित्यक्तव्यं, संकोचः परित्यक्तव्यः, समयः आगतः बौद्धिक युद्धं कर्तुं। नमो नमः। Thank you very much, sir, for your clarity of thought and promotion of Indian knowledge systems, which is the need of the hour. Our guest of honor today, Dr. R. Krishna Gopal, currently serves as the General Secretary of the Rashtriya Swayamsevak Sangh. A respected thinker and organizer, he has played a pivotal role in shaping educational and cultural initiatives of the organization. He is widely recognized for his scholarship, clarity of thought, and leadership in promoting social harmony and national integration. I now invite you, sir, to share your insights on today's program. Please join me in welcoming with a loud applause to the lectern, Dr. Krishna Gopal ji. मंच पर विराजमान हमारे लोकसभा के अध्यक्ष महोदय श्रीमान ओम बिरला जी, और जिनकी पुस्तक का विमोचन आज हुआ, ऐसे श्रीमान राजीव मल्होत्रा जी, श्रीमान बरखेड़ी जी, मीनाक्षी जैन जी, अनुराग शर्मा जी, चमुकन शास्त्री जी और सभागृह में उपस्थित आदरणीय बंधुओं, आदरणीय बहनों,